मित्रेण नमस्कृत्य प्रदुक्ति परिभाव्य च व्याकरण सिद्धांत कौमुदीयं विरच्यते। गत पाठे विश्ववाह शब्दस्य क्रिया दृष्टा, तस्य संप्रसारणं भवति। संप्रसारणम् इति काचित् संज्ञा व्याकरणशास्त्रे, यणः स्थाने प्रयुज्यमानस्य इकः संप्रसारणम् इति संज्ञा। वाहः संप्रसारणं पूट् भवति इत्युक्तम्, अतः विश्ववाहः इत्यादीनि रूपाणि भवन्ति। अत्र विश्ववाह् इति शब्दः ल्वि प्रत्ययान्तः, विश्वं वहति इत्यर्थे, वहश्च इति किञ्चित् सूत्रमस्ति, तेन सूत्रेण ण्वि प्रत्यये कृते विश्ववाह् इति रूपं सिद्ध्यति। अत्र केचन अयं ण्वि प्रत्ययः छन्दस्येव इति वदन्ति, छन्दसि एव ण्वि प्रत्ययः भवति, एवञ्च लोके विश्ववाह् शब्दः प्रयोक्तुं विप्रत्ययान्तः विश्ववाह् शब्दः प्रयोक्तुं न शक्यते इति केचन वदन्ति। अतः छन्दस्येव ण्विः इति पक्षे इति पुनः आरब्धम्। अयं विप्रत्ययः छन्दस्येव इति पक्षे निजन्तात् विच, निच् प्रत्ययान्तात् वहधातोः, अर्थात् विश्वं वाहयति इति अर्थे निजन्तात् वहधातोः विच् प्रत्यये कृते विश्ववाह् शब्दः सिद्ध्यति, अयं लोके अपि प्रयोक्तुं शक्यते। अतः छन्दस्येव ण्विः इति पक्षे निजन्तात् विच् तदा तु क्लेशो नास्ति। पुनश्च अत्र व्याख्याने इतोपि तद्विषये चर्चा अस्ति, निजन्तात् विच इति स्वीकृते लोके प्रयोगः भवितुम् अर्हति, किन्तु ऊठ् न भवति, निच् मध्ये वर्तते इति कारणेन स्थानिवद्भावः भवति, अतः भत्वं भसंज्ञा न लभ्यते, तस्मात् विच् प्रत्ययान्तः विश्ववाह् शब्दः चेत् तदा संप्रसारणम् ऊट् कर्तुं न शक्यते। तस्मात् निजन्तात् वहधातोः क्विप्रत्ययः इति स्वीकर्तव्यम्। क्विप्रत्ययः इति स्वीकृते तु स्थानिवद्भावः नास्ति, क्विप्रत्यये परे स्थानिवद्भावः न भवति इति किञ्चित् सूत्रवार्तिकमस्ति। अतः क्विप्रत्यये कृते स्थानिवद्भावः नास्ति, तस्मात् भसंज्ञा लभ्यते, अतः संप्रसारणम् ऊट कर्तुं शक्यते। तस्मात् अत्र निजन्ताद् विच् इति कथने क्लेशः दोषः कोऽपि न, किन्तु संप्रसारणं कर्तुं न शक्यते, अतः निजन्तात् क्विप्रत्ययः इति स्वीकरणं युक्तम् इति व्याख्याने तद्विषये इतोपि चर्चा वर्तते। एवञ्च ण्विः छन्दस्येव इति पक्षे अन्यः कश्चन प्रत्ययः कर्तव्यो भवति। अस्तु, अग्रिमः शब्दः अनडुः, अनः शकटं तद्वहति, शकटं वहति इत्यर्थे अनडुः शब्दः। किञ्च वृषभः अनडुः इत्यनेन कथ्यते, अनडुः शब्दात् सुप्रत्यये परे अनडुः प्रत्ययस्य हन्याभ्यो इत्यनेन लोपः, अतः अनडुः इत्यवशिष्यते। अत्र किञ्चित् सूत्रमस्ति, चतुरनडुः आम् उदात्तः, अनयोः चतुर्शब्दस्य अनडुः शब्दस्य च आम् भवति, सः उदात्तः। अतः सर्वनामस्थाने परे इति वर्तते,
एवञ्च सुप्रत्ययः सर्वनामस्थानप्रत्ययः तस्मिन् परे अनडुः शब्दस्य आम् भवति आममित् मित्वात् अन्त्यादचः परः अन्तिमः अचकः उकारः तस्मात् परः अनडु आ ह एवञ्च अनाडु आह इति स्थिते पुनः अन्यदेकं सूत्रमस्ति सावनडुहः सौ अनडुहः इति छेदः अस्य अर्थात् अनडुहः नुं स्यात् सौ परे सुप्रत्यये परे अनडुहः नुं भवति एवञ्च अनडुहः अत्र कश्चन एवञ्च नुं कुर्मः नुं भवति चेत् पुनः अन्त्यादचः परः अतः अनडु आ आकारः अन्तिमः च इदानीं तस्मात् परः नुम् अतः अनडु अनडु आ न अत्र सन्धिः भवितुमर्हति सन्धौ सति अनड्वान् अस्तु ततः संयोगान्तस्य लोपः नु ह संयोगः वर्तते संयोगान्तस्य लोपः इत्यनेन हकारस्य लोपे कृते अनड्वान् इति रूपं प्रथमाविभक्तौ एकवचने नकारस्य लोपः न भवति किमर्थं संयोगान्तस्य लोपः इति सूत्रं न लोपः प्रातिपदिकान्तस्य इति सूत्रदृष्ट्या असिद्धं तत्तु परसूत्रम् अस्ति त्रिपाद्यां संयोगान्तस्य लोपः न लोपः प्रातिपदिकान्तस्य इति सूत्रं त्रिपाद्यामेव पूर्वमस्ति अतः असिद्धत्वात् नलोपः प्रातिपदिकान्तस्य इति सूत्रं न प्रवर्तते अनड्वान् इति रूपं सिद्ध्यति अस्तु अत्र कश्चन विचारः आत् इति अधिकारात् अवर्णात् परः अयम् अत्र आम् अपि कश्चन आगमः नुम् अपि कश्चन आगमः आमागमः सर्वनामस्थाने परे विधीयते नुमागमः सुप्रत्यये परे विधीयते अतः विशेषविहितत्वात् नुमागमेन आमागमस्य बाधो भवतु इति प्रश्नः ततः चतुरनडुः रामदात्तः इत्यनेन अनडुः शब्दस्यैव सर्वनामस्थाने परे पञ्चप्रत्ययाः सन्ति किन्तु नुमागमस्तु सुप्रत्यये परे एव अन्यत्र भवितुं नार्हति अतः अयम् अपवादो भवति तस्मात् सावनडुहः इत्यनेन चतुरनडुः रामदात्तः इति सूत्रस्य बाधो भवतु एवञ्च प्रथमाविभक्तेः एकवचने नुमागमः एव भवति आमागमः न भवति इति चेत् तदा उच्यते आत् इत्यस्य अनुवृत्तिः वर्तते सावनडुहः इत्यत्र पूर्वम् आच्छीनद्योर्नुम् इति किञ्चित् सूत्रमस्ति तत्र आत् शीनद्योः नुम् आत् इति पदं वर्तते तस्य अनुवृत्तिः भवति अतः एव आत् इति अधिकारात् इति उक्तम् अर्थात् आत् इत्यस्य अनुवृत्तिः अधिकारो वर्तते अनुवृत्तिरस्ति तस्मात् अवर्णात् नुं भवति इत्येव अर्थः एवञ्च अवर्णात् नुं भवेत् चेत् आदौ आमागमः कर्तव्यः आमागमे अकृते अत्र नुमागमः भवितुं नार्हति तस्मात् अत्र बाध्यबाधकभावो नास्ति सावनडुहः इत्यनेन चतुरनडुः रामदात्तः इत्यस्य बाधो न भवति तदेव उक्तम् आत् इति अधिकारात् अवर्णात् परः अयम् अयं कः नुमागमः अतः इयम् अधिकारः वर्तते इति कारणेन विशेषविहितेनापि नुमा आम् न बाध्यते विशेषविहितानुम् तथापि नुमा आम् न बाध्यते आमा च नुं न बाध्यते एवञ्च बाध्यबाधकभावो नास्ति सोः लोपः अनुयाभ्यो इत्यनेन सुलोपः भवति ततः अनड्वान् इति रूपं सिद्ध्यति
नुम विधि सामर्थ्यात् वसुस्रंसु इति दत्त्वं न अग्रे सूत्रमस्ति वसुस्रंसु ध्वंसु अनडुहां दह पदान्ते अनडु शब्दस्य दकारः विधीयते अग्रे एव अस्ति इदं सूत्रम् अत्र पदान्तत्वम् अस्ति सोः लोपे कृते सुप्तिङन्तं पदम् इत्येन पदसंज्ञा अतः पदान्तस्य दत्त्वं प्राप्तं किन्तु नुम् विधि सामर्थ्यात् दत्त्वं न भवति यदि दत्त्वमेव इष्टं तर्हि नुमागमः व्यर्थः किमर्थं नुमागमे कृतेपि दत्त्वं भवति चेत् नुमागमे अकृते एव तद्रूपं साधयितुं शक्यते हकारः अस्ति हकारस्य एव दत्त्वं भवति एवञ्च दकारान्तं रूपं सिद्ध्यत्येव अतः नुमागमस्य विधानं व्यर्थं स्यात् तस्मात् नुम् विधि सामर्थ्यात् प्रथमा एकवचने वसुस्रंसु इत्यनेन दत्त्वं न भवति संयोगान्तलोपस्य असिद्धत्वात् न लोपो न इदम् उक्तं संयोगान्तलोपः सूत्रं त्रिपाद्यां परसूत्रं हकारस्य संयोगान्तस्य लोपः इत्यनेन लोपे कृते असिद्धत्वात् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपः न भवति अनड्वान् इति रूपं सिद्ध्यति अस्तु अग्रे अनाडु औ सर्वनाम स्थाने परे आमागमः इति उक्तमस्ति चतुरनडुहोः आम सर्वनाम स्थाने परे अतः औ प्रत्यये परे अपि आमागमः भवति अनाडु आह औ यणि अनड्वाह अनड्वान् अनड्वाहो अनड्वाहः अनड्वाहम् अनड्वाहो सर्वनामस्थाने परे आत्वं सम्बुद्धौ कश्चन विशेषः अत्र सूत्रं वर्तते अं सम्बुद्धौ चतुरनडुहोः अं स्यात् सम्बुद्धौ पञ्च आमः अपवादः अयं सम्बुद्धौ अम् अमागमः भवति इति नुमागमः अस्ति एव अतः अनडुः सु इदानीं सम्बुद्धिः सम्बोधन एकवचनं ततः आमागमः इदानीम् अमागमः आमागमं बाधित्वा चतुरनडुहोः इत्यनेन अं सम्बुद्धौ इति सूत्रेण अम् अर्थात् अकारः अनडु अः स ततः नुम् भवति अनड्व न ह स च अनड्वन् स इति जातं हल्याभ्यो इत्यनेन सकारस्य लोपः संयोगान्तस्य लोपः इत्यनेन हकारस्य लोपः हे अनड्वन् इति रूपम् हे अनड्वन् हे अनड्वाहो हे अनड्वाहः द्वितीया बहुवचने सर्वनामस्थानसंज्ञा नास्ति भसंज्ञा भसंज्ञानिमित्तकं कार्यं किमपि नास्ति अतः अनाडुः अस्सिति प्रत्ययः अनाडुः अस् अनाडुः अस्तु एवं संज्ञायां सर्वत्रापि योजनमेव संहिता एव विशिष्टं किमपि नास्ति
अनडुहः अनडुहः ततः अनडुहभ्याम् इत्यत्र अग्रिमम् इदानीमत्र भसंज्ञा वर्तते भसंज्ञा अस्ति इति कारणेन अग्रिमं सूत्रं वसु स्रंसु ध्वंसु अनडुहां दः अन्येषां तु अत्र प्रसक्तिः नास्ति वसु स्रंसु ध्वंसु अनडुहां इति वर्तते अनडुहः दकारो भवति शान्तवस्वन्तस्य वसु इति प्रत्ययः शान्तवस्वन्तस्य स्रंसादेश्च स्रंसु ध्वंसु अनडुः एतेषाञ्च दः स्यात् पदान्ते अत्र अनडुहः दकारः भवति चेत् हकारस्य स्थाने अदोऽन्त्यस्य इत्यनेन अन्त्यस्य हकारस्य दत्त्वम् अतः अनडुद्भ्याम् अनडुद्भ्याम् अस्तु एवञ्च अनडुहा अनडुद्भ्याम् अनडुद्भिः अनडुहे अनडुद्भ्याम् अनडुद्भ्यः अनडुहः अनडुद्भ्याम् अनडुद्भ्यः अनडुहः अनडुहोः अनडुहां सर्वत्र पदसंज्ञा अनडुहि अनडुहोः अनडुः सु पदसंज्ञा अस्ति दत्त्वं सकारः खर्वर्णः तस्मात् खरिच इत्यनेन दकारस्य तकारः अनडुत्सु इति रूपम् शान्त इति किं शान्तवस्वन्तस्य दकारः इत्युक्तं शान्त इति किमर्थम् उक्तम् इति प्रश्नः वस् प्रत्ययः सकारान्तः एव पुनः विशेषणं किमर्थम् इति चेत् विद्वान् इति उदाहरणं दत्तम् अत्र विद्वान् इति विदुधातोः वस् प्रत्यये कृते सिद्धं रूपं प्रथमाभक्तैकवचने विद्वस् इति प्रातिपदिकम् प्रथमा एकवचने विद्वान् इति रूपं भवति अत्र सकारान्तः नास्ति वस् प्रत्ययः नकारान्तः वर्तते शान्तवस्वन्तस्य इति कथनेन प्रथमायाः एकवचने दत्त्वं न भवति अन्यत्र भवति विद्वद्भ्यां विद्वद्भिः सर्वत्र दकारः अस्ति अनेन सूत्रेण एव किन्तु प्रथमैकवचने दत्त्वं नास्ति किमर्थं तत्र नकारः वर्तते तस्मात् शान्तवस्वन्तः न अतः दत्त्वं नास्ति पदान्ते किं पदान्ते एव दकारः भवति इति वर्तते पदान्ते इति किमर्थम् उक्तम् अपदान्ते न भवति स्रस्तं ध्वस्तम् इति उदाहरणं दत्तम् अत्र स्रंस् धातोः कृतप्रत्यये कृते स्रस्तम् इति रूपम् एवं ध्वंसधातोः उक्तप्रत्यये कृते ध्वस्तम् इति रूपम् तप्रत्यये परे स्रंस् ध्वंस अनयोः पदसंज्ञा नास्ति अतः पदान्ते स्रम् अत्र स्रंस् न वर्तते तस्मात् दकारः न भवति स्रंस्रस्तं ध्वस्तम् इत्यत्र अस्तु अग्रिमः शब्दः तुरासाह इति हकारान्तः पुल्लिङ्गः तुरासाह शब्दः तत्र तुरासाह पुनः सुप्रत्ययः ततः हल्ङ्याभ्योत्तरेण सकारस्य रूपः अयं हकारान्तः इत्यतः होढः इति ढत्वं भवति तुरा साढ ततः चरां जशोऽन्ते तुरा साढ इति स्थिते अग्रिमं सूत्रं सहेः साढः सः
साड्रूपस्य सहेहे सस्य मूर्धन्यादेशः स्यात्। अयं साड्रूपः साड् इति वर्तते, साड्रूपस्य सहेहे, सह धातोः एव इदं रूपं, किन्तु अत्र साड् इति रूपमस्ति। साड्रूपस्य सहेहे सस्य सकारस्य मूर्धन्यादेशः अर्थात् ष, मूर्धन्यः षकारः भवति। अतः तुरा षाड् इति रूपं, वावसाने इत्यनेन चत्वे कृते तुरा षाट् तुरा षाट्। एवञ्च यत्र पदसंज्ञा अस्ति तत्र अनेन सूत्रेण षत्वं भवति, पदसंज्ञायाः अभावे षत्वमपि न भवति। यतः तुरा षाड् तुरा साहो, अत्र पदसंज्ञा नास्ति द्विवचने, तस्मात् षत्वमपि नास्ति। तुरा षाड् तुरा षाट् तुरा साहो तुरा साहः, तुरा साहं तुरा साहौ तुरा साहः, तुरा साह तुरा षाड्भ्यां, भ्यामि परे पदसंज्ञा अस्ति, अतः होठः इति ढत्वं झलां दशवन्ते इत्यनेन अल्पप्राणः डकारः। तुरा षाड्भ्यां तुरा षाड्भिः तुरा साहे तुरा षाड्भ्यां तुरा षाड्भ्यः, तुरा साहः तुरा षाड्भ्यां तुरा षाड्भ्यः, तुरा साहः तुरा साहोः तुरा साहा, तुरा साहि तुरा साहोः, तुरा षाट्सु तुरा षाट्सु। अत्र डस्सि थुट् इत्यनेन सकारे परे थुडागमः विकल्पेन, थुडागमे कृते खरित इति चर्त्वम्, अतः तुरा षाट्सु दृढागमे अकृते तुरा षाट्सु इति रूपद्वयम्। अस्तु, तुरं सहते इत्यर्थे छन्दसि सह इति अन्वि, तुरं सहते इत्यर्थे निप्रत्ययः, किन्तु निप्रत्ययः छन्दसि, लोके साहयते सहधातोः निजन्तात् विप्, अन्येषामपि दृश्यते इत्यनेन दीर्घः, साहयते सा तुरा षा षाट् तुरा साह इति रूपं सिद्ध्यति। अस्तु, एवञ्च हकारान्ताः शब्दाः समाप्ताः। आदौ लिह् शब्दः दृष्टः, हकारान्तः होढः इति धत्तुं, ततः दुः शब्दः दकारादि दादिः धातुः, दुः शब्दः दृष्टः, तस्य धत्वं भवति इत्युक्तम्। ततः दृह् शब्दस्य विकल्पेन तत्त्वं तद् दृष्टं। ततः विश्ववाह् शब्दः सम्प्रसारणं भवति। ततः अनडुः शब्दः तस्य आमागमः नुमागमः दत्त्वम् इति कार्यत्रयम्। अग्रे अनडुः शब्दस्य रूपाणि दृष्टानि, अन्ते तुरासाः इत्यस्य प्रत्ययः दृष्टः। इत्येवं हकारान्ताः समाप्ताः। अग्रे वकारान्त हलन्तपुल्लिङ्गे वकारान्तप्रकरणं, वकारान्तशब्दाः, तत्र वकारान्तः सुदिव् शब्दः, सुदिव् सुप्रत्ययः, दिवशब्दः स्त्रीलिङ्गे वर्तते, अतः अत्र समासः कृतः अस्ति। शोभनाद्यौः यस्य इति बहुरी समासः, समासे कृते पुल्लिङ्गे अयं शब्दः वर्तते। सुदिवसु इति स्थिते अग्रिमं सूत्रं, दिव औत्, दिव् इति प्रातिपदिकस्य औत् स्यात् सौ परे, सुप्रत्यये परे दिव् इत्यस्य
औत् आदेशः भवति अलोन्त्यस्य इत्यनेन अन्त्यस्य वकारस्य स्थाने अयम् आदेशः अतः सुदि औ स यणिकृते सुद्यौस् सुद्यौस् ऋत्वं विसर्गः सुद्यौः अत्र लोपः न भवति किमर्थं हलन्तः न इदानीम् आदेशकृते अतः ऋत्वं विसर्गः स्थानिवद्भावेन वकारस्य स्थाने औकारः भवति अतः स्थानिवद्भावेन हल्त्वम् आनीय सुप्रत्ययस्य लोपः भवतु इति चेत् तदा अल्विधित्वं भवति हलिङ्याभ्यो इत्यत्र हलमाश्रित्य सोः लोपः विधीयते एवञ्च हलिङ्याभ्यो इति अल्विधिः अलाश्रयः विधिः अतः अनल्विधौ इति निषेधः अस्ति अल्विधौ स्थानिवद्भावः नास्ति तस्मात् अनल्विधित्वेन स्थानिवद्भावः न भवति अतः हलिङ्याभ्यो इति सूत्रं न प्रवर्तते तदेव उक्तम् अल्विधित्वेन स्थानिवत्त्वाभावात् हलिङ्याप् इति सुलोपो न सुद्यौः सुदिव् औ सुदिवौ सुदिव् अह सुदिवः सुदिवं सुदिवौ सुदिवः सुदिवा सुदिव्भ्याम् इति स्थिते पदसंज्ञा सुदिव्भ्याम् अत्र सूत्रमस्ति दिव उत् दिवः अन्तादेशः उकारः स्यात् पदान्ते पदसंज्ञा अस्ति अतः पदान्ते दिवः उकारः अन्तादेशः तस्मात् वकारस्य स्थाने उकारे कृते सुदिवुभ्याम् यण् सुद्युभ्याम् सुदिवा सुद्युभ्यां सुद्युभिः सुदिवे सुद्युभ्यां सुद्युभ्यः सुदिवः सुद्युभ्यां सुद्युभ्यः सुदिवः सुदिवोः सुदिवां भसंज्ञायां किमपि नास्ति पदसंज्ञा अस्ति चेत् उत्तमं सुदिवि सुदिवोः उत्तमं भवति सुद्युषु उकारः अतः षत्वमपि आदेशप्रत्ययो सुद्युषु अस्तु इत्येवं वकारान्तः शब्दः समाप्तः अग्रे अथ हलन्तपुल्लिङ्गे रेफान्तप्रकरणं रेफान्तः शब्दः चतुर्शब्दः वर्तते रेफान्तः चतुर् अयं नित्यबहुवचनान्तः अतः बहुवचनप्रत्ययः एव भवति चतुर्जस् अर्थात् अस् इत्यवशिष्यते इदानीम् अस् प्रत्ययस्य सर्वनामस्थानसंज्ञा अस्ति तस्मात् चतुरणुहोरामुदात्तः इत्यनेन आमागमः पूर्वम् इदं सूत्रं पठितं चतुर् अनडुः अनडुः शब्दस्य आम् भवति इत्युक्तं चतुर्शब्दस्यापि तेन सूत्रेणैव आम् च चतु आ ऋ अस् यण् चत्वार् अस् संहिता चत्वारः द्वितीयविभक्तिबहुवचने सर्वनामस्थानसंज्ञा नास्ति अतः आम् न भवति चतुरः चत्वारः चतुरः चतुर्भिश्चतुर्भिः चतुर्भ्यः चतुर्भ्यः षष्ठी बहुवचने चतुर् आम् इति स्थते अग्रिमं सूत्रं षट् चतुर्भ्यश्च
षट संज्ञकेभ्यः षट इति काचित् संज्ञा इति पूर्वमपि उक्तं षट संज्ञकेभ्यः षणान्ताः षटो इति सूत्रमस्ति षकारान्ताः नकारान्ताश्च षट संज्ञां प्राप्नुवन्ति तद्विषये पुनः अग्रे उदाहरणं प्राप्यते चतुर्शब्दः अत्र वर्तते षट संज्ञकेभ्यः चतुरश्च परस्य आमः नुडागमः स्यात् सामान्यतः हलन्तात् नुडागमः नास्ति अजन्तात् तु ह्रस्वनद्यापो नुट इति नुडागमः भवति हरीणां नदीनां सर्वत्र नुडागमः कृतः किन्तु हलन्तेषु केषाञ्चित् नुडागमः वर्तते चतुर्शब्दादपि नुडागमः भवति षट् संज्ञकेभ्यः चतुरश्च परस्य आमः नुडागमः अतः नुडागमये कृते चतुर् नाम इति रूपम् ततः रेफः वर्तते तस्मात् णत्वं चतुर् नाम अत्र ततः अचोरहाभ्यां द्वे इत्यनेन द्वित्वम् अचः पराभ्यां उकारः च तस्माद् रेफः अस्ति तस्माद् णकारः वर्तते रेफात् परस्य णकारस्य द्वित्वम् अचोरहाभ्यां द्वे अचःपराभ्यां रेफहकाराभ्यां परस्य यरः द्वित्वम् इयं नकारः यर् प्रत्याहारे अन्तर्भवति अतः द्वित्वम् एवञ्च चतुर्न न आं चतुर्नाम् इति रूपम् अस्तु सप्तमी बहुवचने चतुर् सु सु प्रत्ययः अत्र चतुर्स इति स्थिते रेफस्य विसर्गः न भवति इति सूत्रं वर्तते रोः सुपि सप्तमी बहुवचने रोः एव विसर्जनीयः न अन्यरेफस्य अत्र सकारः खर्वर्णः एवञ्च खरवसानयोः विसर्जनीयः इति सूत्रेण सकारे परे अस्य रेफस्य विसर्गः प्राप्तः तस्य अपवादसूत्रमिदं सप्तमी बहुवचने रोः एव विसर्जनीयः रोः इति वर्तते रुः इति ससजुषो रुः इत्यनेन रुत्वं विधीयते तस्य एव विसर्गो भवति अत्र तु साक्षादयं रेफान्तः एव शब्दः ससजुषो रुः इति सूत्रं न प्रवृत्तं तस्मात् अस्य रेफस्य विसर्गः न भवति एवञ्च चतुर्सु इत्येव अवशिष्यते इदानीं षत्वं भवति अतः चतुर्षु आदेशप्रत्ययोः इत्यनेन षकारः रेफः अस्ति इति का इत्यतः द्वित्वं प्राप्तम् अचोरहाभ्यां द्वे अतः पराभ्यां रेफाकाराभ्यां परस्य यरः द्वित्वम् इति षकारस्य द्वित्वे प्राप्ते अग्रिमं सूत्रं शरोचि अचि परे शरः न द्वेस्तः षु इत्यत्र उकारः अस्ति अच् अचि परे शरः शरकः अयं षकारः मूर्धन्यः तस्य द्वित्वं न भवति अतः चतुर्षु इत्येव रूपम् अस्तु अग्रे प्रियचतुर्शब्दः प्रियाः चत्वारः यस्य सः प्रियचतुर् इति प्रियचतुर्शब्दः तु
तत्र सर्वेषु वचनेषु भवितुम् अर्हति एवञ्च प्रियचतुर्सु इति स्थिते सर्वनामस्थानप्रत्ययः इत्यतः चतुर्णोरामुदात्तः इत्यनेन आम् अतः प्रियचत्वार् रूपं प्रिय चत्वार् आमी कृते यण् प्रियचत्वार् स हनियाभ्यो इत्यनेन सुप्रत्ययस्य लोपः रेफस्य विसर्गः प्रियचत्वाः इति रूपम् प्रियचत्वाः प्रियचत्वारौ प्रियचत्वारः सर्वत्र सर्वनामस्थाने परे आम् वर्तते सम्बोधने अम् इति उक्तं पूर्वम् अतः हे प्रियचत्वः अम् सम्बुद्धौ आमः अपवादः हे प्रियचत्वः हे प्रियचत्वारौ हे प्रियचत्वारः प्रियचत्वारं प्रियचत्वारौ प्रियचतुरः प्रियचतुरा प्रियचतुर्भ्यां प्रियचतुर्भिः इत्यादीनि रूपाणि नुडागमः न भवति प्रियचतुर् आम् इति स्थिते षट्चतुर्भ्यश्च इत्यनेन यः नुडागमः विधीयते सः गौणत्वे तु नुडु नेष्यते गौणत्वे अत्र तु गौणः किमर्थम् अन्यपदार्थप्रधानः अयं बहुव्रीहिसमासः अतः गौणत्वात् चतुर्शब्दार्थः गौणः तस्मात् गौणत्वे तु नुट् न इष्यते नुरागमः न भवति तस्मात् प्रियचतुराम् इत्येव प्राधान्ये तु स्यादेव चतुर्शब्दार्थस्य प्राधान्ये नुडागमः स्यादेव प्राधान्यं कदा भवति तत्पुरुषसमासः कर्तव्यः उत्तरपदार्थप्रधानः भवेत् चेत् तत्पुरुषसमासः भूरिः चेत् अन्यपदार्थप्राधान्यम् अतः प्राधान्ये यदा तत्पुरुषसमासः क्रियते तदा नुडागमः भवत्येव परमचतुर्णाम् अत्र तु तत् कर्मचारयः अर्थात् तत्पुरुषसमासः तस्मात् नुडागमः वर्तते परमाः चत्वारः अस्तु इति रेफान्ताः शब्दाः अग्रे हलन्तपुल्लिङ्गे लकारान्तप्रकरणं लकारान्तः कमल् शब्दः अयं तु साक्षात् सिद्धो न तत् कमालशब्दात् सनाद्दिप्रत्ययः कृतः अस्ति तत्करोति तदाचष्टे इत्यर्थे णिच् प्रत्ययः वर्तते एवञ्च कमलम् कमलशब्दात् अथवा कमलाशब्दात् कमलालक्ष्मीः कमलाशब्दात् णिच् प्रत्यये कृते कमल् इति रूपम् कमलं कमलां वा आचक्षाणः आचक्षाणः तत्करोति तदाचष्टे इति वार्तिकम् आचष्टे इत्यस्ति अतः आचक्षाणः इति पदं योजितं वदति इत्यर्थः आचष्टे इत्यस्य तस्मिन्नर्थे णिच् प्रत्ययः णिचि कृते कमल् इति तत्र णिच् णिजन्तात् क्विप् प्रत्ययः कर्तव्यः णिच् कृते धातुः भवति तस्मात् प्रातिपदिकं निर्मातुं धातोः पुनः कृत् प्रत्ययः कश्चन कर्तव्यो भवति अतः निजन्तात् क्विप्रत्यये कृते कमल् इति प्रातिपदिकं कमल् कमलौ कमलः इति रूपाणि कोऽपि विशेषः नास्ति कमलषु इति सप्तमी बहुवचने इति लकारान्ताः अथ मकारान्तशब्दाः मकारान्तः प्रशां शब्दः प्रशां स हलङ्याभ्यो इत्यनेन सकारस्य लोपः कमलं कमल् इत्यस्य कः अर्थः कमलं करोति तत् करोति कमलं करोति कमलं निर्माति इति एकः अर्थः कमलमाचष्टे कमलं वदति कमलां वदति इति द्वितीयः अर्थः यः कमलं करोति सः कमल् अस्तु अयं णिच् प्रत्ययस्य अर्थः सनादिप्रत्ययः अयं कश्चन
अग्रे प्रशाम शब्द प्र उपसर्गपूर्वक शमुधातुः तस्मात् क्विप् प्रत्यये कृते प्रशाम इति रूपम्। अत्र किञ्चित् सूत्रमस्ति मो नो धातोः मान्तस्य धातोः नः स्यात् पदान्ते मकारान्तस्य धातोः प्रशामिति मकारान्तः धातुः तस्य नकारः भवति मकारस्य स्थाने नकारः भवति पदान्ते सुप्रत्ययस्य लोपे कृते सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा वर्तते अतः मकारस्य नकारे प्रशान् नकारस्य असिद्धत्वात् न लोपः प्रातिपदिकान्तस्य इति सूत्रं न प्रवर्तते इदम् अष्टमे अध्याये द्वितीयपादे वर्तते न लोपः प्रातिपदिकान्तस्य इति सूत्रं पूर्वमेव अस्ति अतः असिद्धत्वात् लोपो न भवति नत्वस्य असिद्धत्वात् न लोपो न अस्तु प्रशाम्यति इति प्रशान् प्रशामौ प्रशामः उपसंज्ञा वर्तते चेदेव पदसंज्ञा वर्तते चेत् मकारस्य नकारः अन्यत्र किमपि न भवति किञ्च प्रशान् प्रशामौ प्रशामः प्रशामं प्रशामौ प्रशामः प्रशामा प्रशान्भ्याम् अत्र नत्वं प्रशान्भ्यां प्रशान्भिः प्रशामे प्रशान्भ्यां प्रशान्भ्यः प्रशानः प्रशान्भ्यां प्रशान्भ्यः प्रशानः प्रशानो प्रशानोः प्रशानसु इति रूपाणि अस्तु शम उपशमे इति धातु शाम्यति इति लटि रूपम् अग्रे मकारान्तः पुल्लिङ्गः किं शब्दः अयं सर्वनामशब्दः वर्तते किं सुप्रत्ययः किं सु इति स्थिते सूत्रं किमः कः किमः कः स्यात् विभक्तौ इति विभक्तौ परे अर्थात् सर्वेषु प्रत्ययेषु परेषु किमः क इति आदेशो भवति अतः क सु किञ्च क इत्यादेशे कृते अयम् अकारान्तः शब्दः जातः किञ्च अकारान्त सर्वनामशब्दवत् अर्थात् सर्वशब्दवत् अस्य रूपाणि कर्तव्यानि किञ्च कः कः कौ के किं कं कौ कान् केन काभ्यां कैः कस्मै सर्वस्मै कस्मै काभ्यां केभ्यः किञ्च सर्वाण्यपि रूपाणि अकारान्त सर्वशब्दवत् एव भवन्ति अकच्छहितस्याप्ययम् आदेशः अकच् कृते अपि अयमेव आदेशः भवति अकच् तत्र अव्यय सर्वनाम्नाम् अकच् प्राक्तेः इति किञ्चित् सूत्रमस्ति पूर्वमपि इदम् उल्लिखितमासीत् तत्र अर्थविशेषे केचन अर्थाः वर्तन्ते तच्चितप्रकरणे अल्पे अज्ञाते इत्याद्यर्थाः तेषु अर्थेषु सर्वनामशब्दात् अकच् प्रत्ययः विधीयते अकचि कृते अपि क इत्येव आदेशः भवति अतः रूपं समानम् किञ्च अकजन्तस्यापि अयमेव आदेशः अकच्छहितस्यापि अयम् आदेशः भवति अस्तु ततः मकारान्तः पुल्लिङ्गः इदं शब्दः इदं स इति स्थिते त्यदादीनाम् अह इति सूत्रं पठितं त्यदादीनाम् अह स्यात् विभक्तौ परतः त्यदादिगणः सर्वनामगणस्य अन्तर्गणः अयं त्यत् तत् एतत् इदम् अदस् इत्यं केचन शब्दाः सन्ति त्यदादीनाम् अकारः अन्तादेशः भवति विभक्तौ परतः इदं शब्दः अपि त्यदादिषु वर्तते अतः अकारः प्राप्तः अर्थात् मकारस्य स्थाने अकारादेशः प्राप्तः तस्य बाधकं सूत्रं वर्तते अग्रिमम् इदमो मह इदमः मस्य महस्य सोपरे इदमः मकारस्य मकारः एव भवति किमर्थं मकारस्य मकारः एव विधीयते अन्येषाम् आदेशानां व्यावृत्त्यर्थम् अन्यः कोऽपि आदेशः न भवति इति वक्तुं मकारस्य स्थाने मकारः एव विधीयते सौ परतः त्यदाद्यत्वापवादः त्यदादीनामः इति सूत्रेण यः अकारः प्राप्तः तस्य अपवादः अतः इदम् इत्येव अवशिष्टम् इदं स
तिष्ठते अग्रिमं सूत्रं पुनः इदोई पुंसि इदमः इदः ऐ स्यात् सौ पुंसि इदमः इदं शब्दे इद् इत्यः भागः वर्तते इद् इदं इद् इत्यस्य स्थाने ऐ इति आदेशः भवति सौ सुप्रत्यये परे पुल्लिङ्गे अतः इद् तस्य स्थाने ऐ आदेश कृते अय अम अयम अयम स हल्ङ्याभ्योदयेन सुप्रत्ययस्य लोपः अतः अयम इति रूपं प्रथमाविभक्ति एकवचने ततः द्विवचने इदम् औ अत्र तु तदादीनामः इति प्रवर्तते एकवचने एव नास्ति इत्युक्तम् तदादीनामः इत्यनेन अकारे कृते इद अ औ अतो गुणे अपदान्ताद् अकारात् गुणे परतः अकारः गुणवर्णः एवञ्च गुणवर्णे परतः पररूपम् अर्थात् उभयोः स्थाने दकारोत्तरवर्ति अत्र एकः अकारः अस्ति अयमेकः अकारः उभयोः अकारयोः स्थाने अकारः एव आदिश्यते अतः इद औ इति स्थिते सूत्रम् अग्रिमं दश्च इदमः दस्य महस्य विभक्तौ इदमः दकारस्य स्थाने मकारादेशः भवति विभक्तौ परतः अतः इद इत्यस्ति दकारस्य मकारादेशे कृते इमा औ वृद्धि इमौ तो अयम् इमौ एवमेव बहुवचने अपि प्रक्रिया इदं सो औ जस् अस्यत्यवशिष्यते तत्र तदादीनामः इत्यनेन अकारः ततः अतो गुणे इद अस् सर्वनाम शब्दः अयम् अतः जसशि इति सूत्रं कृतमासीत् तेन शि अर्थात् इति आदेशो भवति दकारस्य मकारः इमे इति रूपं सर्वशब्दवत् प्रक्रिया कर्तव्या अस्तु अयम् इमौ इमे त्यदादेः सम्बोधनं नास्ति त्यदादीनां सम्बोधनविभक्तिः नास्ति इति उत्सर्गः इत्युक्तम् इति सामान्यः नियमः अस्तु अतः सम्बोधनविभक्तिः अत्र न प्रदर्श्यते इति अतः द्वितीयाविभक्तिः इमम् इत्येव अर्थात् दकारस्य मकारः इमम् इमौ इमान् अग्रे तृतीयाविभक्तौ इदम् ता ततः तदादीनामः अतो गुणे इद इति भवति इद टा अकारान्तः इति कारणेन प्रत्ययस्य टाङ् असिङ्गसामिनात् स्याः इति सूत्रेण इन इत्यादेशः रामेण सर्वेण सर्वत्र इन इत्यादेशः कृतः अत्रापि इन इत्यादेशः भवति इद इन इदानीम् अग्रिमं सूत्रमस्ति अककारस्य इदमः इदः अन् स्यात् आपि विभक्तौ इति अककारस्य इति किमर्थम् उक्तं पूर्वमपि इदानीं सूत्रम् आगतं तत्र अव्यये सर्वनाम्नाम् अकच् प्राप्तेः इत्यनेन अकच् विधीयते सर्वनाम्नाम् अककारस्य इत्यनेन ककारः न भवेत् अर्थात् अकचि कृते ककारः भवति किञ्च अकचि कृते इदं सूत्रं न प्रवर्तते अकचि अकृते इदमः इदः अन् भवति इद् इत्यस्य स्थाने अन् अतः अन् अकारः अस्त्येव इद इत्यस्ति इद् इत्यस्य अन् अन् अ इन गुणः अनेन अस्तु
ततः पुनः इदं व्याम तदादीनामः अतो गुणे इदभ्याम् किञ्च इदभ्याम् इति स्थिते पुनः सूत्रमस्ति हलि लोपः अककारस्य इदमः इदः लोपः स्यादापि विभक्तौ किञ्च इदमः इद् इत्यस्य लोपः भवति आपि हलादौ हलादौ विभक्तौ परतः इद् इत्यस्य लोपः इद् इत्यस्य लोपे कृते ओ इत्यवशिष्यते अ भ्याम् ततः दीर्घः रामाभ्याम् इत्यादौ अदन्तस्य अङ्गस्य दीर्घः कृतः एवमत्रापि अदन्तम् अङ्गं नास्ति किमर्थं केवलम् अकारः एव वर्तते अकारान्तं किमपि नास्ति किन्तु व्यपदेशवद्भावः इति गतपाठे उक्तम् अकारान्तः रामशब्दः सर्वशब्दः इति अकारान्ताः तद्वत् अत्रापि कार्यं भवति अयमेव व्यपदेशवत् भावः इति कथ्यते एवञ्च व्यपदेशवद्भावेन अत्रापि दीर्घः भवति अतः आभ्याम् अस्तु अनेन आभ्याम् व्यपदेशिवद्भावविधायकं सूत्रमस्ति अग्रिमम् आद्यन्तवदेकस्मिन् इति वस्तुतः अग्रे भाष्ये इदम् आद्यन्तवत् इति निवार्य व्यपदेशिवत् इत्येव पदम् आनीतं व्यपदेशवदेकस्मिन् इत्येव परिष्कृतम् किन्तु पाणिनेः सूत्रं तु आद्यन्तवदेकस्मिन् इति वर्तते एकस्मिन् क्रियमाणं कार्यम् आदौ इव अन्ते इव च स्यात् तदादौ तदन्ते च यथा कार्यं क्रियते तथा एकस्मिन्नपि कार्यं भवति एकः एव वर्णः वर्तते अ इति तदन्तस्य अकारान्तस्य यथा कार्यं भवति तथा एकस्य वर्णस्य अपि कार्यं भवति एवं तदादेः किमपि कार्यम् उक्तं चेत् तदपि एकस्य वर्णस्य अपि तद्वदेव कार्यं भवति इति अस्य अर्थः अतः अत्रापि तदन्तवत् अत्र कार्यं भवति अर्थात् दीर्घो भवति आभ्याम् इति रूपं सिद्ध्यति च अनेन आभ्यां बहुवचने इदम् अन्यत् उदाहरणम् इति पृष्टम् अन्यद् उदाहरणं सद्यः कुत्रापि आगतं खलु गतपाठे आगतं वा व्यपदेशिवत् इति पदं विशिष्टः उपदेशः व्यपदेशः तत्र दुःशब्दे अपि आगतं धातोः अवयवः एकाच् दुः इत्यत्र अवयवः एकाच् कोऽपि नास्ति स एव धातुः स एव एकाच् अतः तत्र व्यपदेशिवद्भावेन एकाचो पशुपश् इत्यनेन पश्भावः भवति इत्युक्तम् यत्र तदादिः तदन्तः इति वक्तुं न शक्यते तादृशस्थाने व्यपदेशिवद्भावेन यथा तत्र तदन्तस्य कार्यं भवति तथा इदानीम् एकः एव पुत्रः वर्तते चेत् ज्येष्ठपुत्रः कः इति प्रश्ने कृते अयमेव स एव ज्येष्ठपुत्रः भवति ज्येष्ठपुत्रस्य कार्याणि अपि स एव कुर्यात् कनिष्ठपुत्रः कः इति प्रश्ने कृते स एव कनिष्ठपुत्रः तस्य कार्याण्यपि स एव कुर्यात् एवञ्च अयमेव व्यपदेशवद्भावो नाम यदा एकः एव भवति ज्येष्ठवत् अपि कार्यं करोति कनिष्ठवदपि अयमेव कार्यं करोति तद्वत् यदि एकः एव वर्णः वर्तते तदादेः यत् कार्यं भवति तदपि अस्यैव भवति तदन्तस्य यत् कार्यं भवति तत् अपि अस्यैव भवति इत्यर्थः अस्तु अयमेव व्यपदेशवद्भावः इति व्यवह्रियते अग्रे इदं शब्दः तस्मात् भिस् प्रत्ययः पुनः तदादीनामः अतो गुणे इद इदानीम् अकारान्तः
अतो भिषा ऐस इति सूत्रेण भिषा ऐस आदेशः भवेत् किन्तु अग्रिमं सूत्रमस्ति न इदमदसोः अकोः नेदमदसोः रकोः अककारयोः इदमदसोः भिषः ऐस न स्यात् इञ्च अककारयोः इत्यस्ति अर्थात् अकच न क्रियते चेदेव अकच कृते ऐस भवति अककारयोः इदम् अदसोः इदम् शब्दः अदस् शब्दः अनयोः भिषः ऐस न भवति भिस् प्रत्ययस्य स्थाने ऐस आदेशः न भवति अतः अत्रापि ऐस आदेशः न भवति एवञ्च हलादिः अयम् प्रत्ययः इत्यतः आपि हलादौ परतः इदमः इद् इत्यस्य लोपः एवञ्च अ भिस् इदानीं बहुवचने छल्येत् इति सूत्रं पठितं तेन सूत्रेण अकारस्य स्थाने एकारः अतः एभिः इति रूपम् अस्तु चतुर्थी पुनः इदं टाभ्यां भिः स्ञे इति प्रत्ययः अत्र पुनः तदादीनामः अतो गुणे इद ङे इदानीम् अकारान्त सर्वनामशब्दः इति कारणात् सर्वनाम्नः स्मै इति सूत्रेण स्मै इति आदेशः इद स्मै ततः इद् इति इत्यस्य लोपः अस्मै अत्र कश्चन प्रश्नः भवितुमर्हति आदौ इद् इत्यस्य लोपः कर्तव्यः उत स्मै इत्यादेशः कर्तव्यः इति किमर्थं यदि स्मै इति आदेशात् प्रागेव यदि स्मै इति आदेशः न क्रियते तर्हि वस्तुतः अयम् ए इति प्रत्ययः मकारस्य इत्संज्ञा अस्ति किञ्च ए इति प्रत्ययः अर्थात् अजादिप्रत्ययः अजादिप्रत्ययः चेत् अजादौ प्रत्यये परे अन इत्यादेशः भवति अनाप्यकः इत्यनेन अतः स्मै आदेशे कृते इद् इत्यस्य लोपः कर्तव्यः भवति स्मै इत्यादेशे अकृते तदा इद् इत्यस्य स्थाने अन इत्यादेशो कर्तव्यः किञ्च आदौ किं कर्तव्यम् आदौ स्मै इत्यादेशः कर्तव्यः उतः इदः स्थाने कश्चन आदेशः कर्तव्यः इति प्रश्ने स्मै इत्यादेशः नित्यः अर्थात् इद् इत्यस्य स्थाने कोऽपि आदेशः भवतु न भवतु स्मै भवत्येव किन्तु स्मै इत्यादेशे कृते इद् इत्यस्य अन इत्यादेशः कर्तुं न शक्यते किमर्थं तदा हलादिप्रत्ययः जातः अतः लोपः एव कर्तव्यः एवञ्च स्मै इत्यादेशः नित्यः अतः नित्यत्वात् आदौ स्मै इत्यादेशः एव कर्तव्यः स्मै आदेशे कृते इदानीं हलादिः प्रत्ययः इति कारणेन इद् इत्यस्य भागस्य लोपे कृते अस्मै इति रूपम् अस्तु एवमेव अग्रेपि अस्मै आभ्याम् एभ्यः आभ्याम् इति हलादिप्रत्ययः अतः इदः लोपः एभ्यः बहुवचने चल्येदित्यनेन एत्वम् अकारस्य किञ्च अकारान्तशब्दवदेव प्रक्रिया भवति हलादौ प्रत्यये परे इद् इत्यस्य लोपः केवलम् अकारः अवशिष्यते अस्मात् आभ्याम् एभ्यः अस्य अनयोः अत्र ओस् इति अजादिप्रत्ययः अजादौ प्रत्यये परे इद् इत्यस्य स्थाने अन् अन इति आदेशः अन् आदेशः अतः अन ओस् ततः अकारान्तशब्दवत् रामयोः सर्वयोः इत्यत्र यथा एकारः कृतः ओसि च एवम् अनयोः इत्यत्रापि एत्वम् एचोयवायावः अनयोः एषां सर्वनामशब्दः अतः सुडागमः कृतः अस्ति आमि सर्वनाम्नः सुट सर्वेषाम् इत्यत्र यथा तद्वत् अस्मिन् अनयोः एषु इत्येवं रूपाणि यदि अकच् भवति इदं शब्दस्य तदा त्रीणि सूत्राणि न प्रवर्तन्ते यत्र यस्मिन् सूत्रे अककारयोः इत्यासीत् तानि सूत्राणि न प्रवर्तन्ते नेदमदसोवरकोः इत्यत्र अककारयोः इत्यस्ति पुनः हलिलोपः इत्यत्र अककारयोः इत्यस्ति एवम् अनाप्यकः इत्यत्रापि अककारस्य इत्यस्ति अतः एतानि त्रीणि सूत्राण्यपि अकचि कृते न प्रवर्तन्ते अतः रूपाणि दत्तानि अत्र ककारयोगे तु अयकम् इमकौ इमके इमकम् इमकौ इमकान् इमकेन इमकाभ्याम् इत्यादि
अस्तु अग्रे अग्रिम पाठे चिन्तयामः अनुवादेश विषये वर्तते तत् अग्रे पश्यामः अनेन एनेन इति रूपद्वयम् अस्ति इदं शब्दस्य तस्यैव अनुवादेशः इति कथ्यते तद्विषये अग्रिमं सूत्रं मुनित्रयं नमस्कृत्य विदुक्तिः परिभाव्य च व्याकरणसिद्धान्तकौमुदीयं विरच्यते।